श्रीमन्नारायणीयं डब्बयोकटवदशकं केशी व्योमासुरुल वध यत्नेषु सर्वेष्वपि नावकेशी केशीसभोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रुक्षैर्नादैः भवद्विलोकावधि गोपवाटीं प्रमद्यपापः पुनरापतत्वाम् तार्क्ष्यार्पिताङ्घ्रेस्तव ताक्ष एष चिक्षेपवक्षो भुवि पादं। भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य खुरां चलम् द्रागमुं च च चिक्षेपिथ दूरदूरं स मूर्छितोऽपि ह्यतिमूर्च्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतधीश्च बाहादण्डं यथास्तस्य मुखे तदानीम् तद् वृद्धि रुद्ध स्वस नोगतासुः सप्ति भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशोः सुराणां प्रसादके नूतना इवाश्वमेधे कृतेत्वया हर्षवशात् केशवनामधेयम् तं सायते सुतत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुध्य वाच प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतोऽभूः कदापि गोपैः सहकाननान्ते नीलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभिदो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वापि दधे शिलाभिस्त्वया च बुद्ध्वा परिमद्दितोऽभूत् एवं विधैश्चाद्भुतखेलिग्भेदैः आनन्दमूर्चा मतुलां व्रजस्य పదే పదే నూతన నూతనయన్నసీమా పరాత్మరూపిన్ పవనేశ పాయా కేశీ వధ అను డెబ్బది ఒకటవ దశకం సమాప్తం